समवेतायुयुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय। सञ्जय उवाच दृष्ट्वा तु पाण्डवानेकान् यूनां दुर्योधनस्तथा आचार्यमुपसंगम्य राजा वचनमब्रवीत् पश्यैतां पाण्डुपुत्राणाम् आचार्यमहतीं जगूम् यूनां द्रुपदे पुत्रेण तव शिष्येण धीमता अत्र सूरामहेश्वासा भीमार्जुनसमायुधे युयुधानो विराटस्य द्रुपदस्य महारथः दृष्टकेतुश्चेकितानः काशीराजश्च वीरवान् पुरुजित् कुन्तिभोजस्य सैन्यश्च नरपुङ्गमः युधामन्युश्च विक्रान्त उत्तमोजाश्च वीरवान् सौभद्रो द्रौपदेयश्च सर्व एव महारथाः अस्माकं तु विशिष्टाये तानि भोजद्विजोत्तमा नायका मम सैन्यस्य संज्ञातान्तां प्रकीर्तिते भवान् भीष्मस्य कर्णस्य कृपाश्च समितिञ्जयः अश्वत्थामविकर्णस्य सौमदत्तिस्तथैव च अन्ये च बहवोऽसुरा मदैत्यत्यक्तजीविता नानाशस्त्रपहरणाः सर्वे युद्धविशारदाः अपड्यादन्तदस्माकं बलं भीष्माभिरक्षितां पर्यादन्तितमेतेषां बलं भीमाभिरक्षिताम् अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयनहरसा कुरु वृद्धा पितामहः सिंहनादभिरद्योच्चैः सङ्गो धर्मो पृथक् पृथक् तथा सङ्गास्तवीर्यस्य परमानखगोमुखाः सासैभ्याभ्यहन्यन्त स सद्भक्तुमयो भवान् तथा श्वेतैर्हृदयुक्ते माते सन्धगे स्थितौ माधवा पाण्डवाश्चैव देव्यो सङ्गो प्रदत्मतो पाण्ड्यजानं ऋषिकेशो देवदत्तं धनञ्जयः पौण्डवतर्मो महासङ्गो हेमकर्मा विकोदरः अनन्तविजयः राजा कुन्ते पुत्रो युधिष्ठिरः नकुलाः देवस्य सभोस्मरिपुष्पको काशस्परमेश्वासः शिखण्डी च महारथः दृष्टाद्रुमलो विराटस्य सात्विकिस्ता पराजिता द्रुपदो द्रौपदेयश्च सर्वसा प्रवीपते सौभद्रश्च महाबाहु सङ्गो धर्मो पृथक् पृथक् सभोषुधाश्चराष्ट्राणां हृदयानि वदादयात् नभश्च प्रभविञ्चैव तुमलो बहुनादयात् अथावस्थितां दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः पदहित्रे सहस्रसम्पाते धनुरुद्धव्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमाह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथमस्तः परमेक्षुता यावदेतान् निरीक्षेऽहं योद्धुकामानवस्थिताः कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्समानान् वेक्षेऽहं य एतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धे युद्धे प्रियचिकीर्षवः सञ्जय उवाच एवमुक्तो ऋषिकेशो गृणाकेशेन भारतः सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणा परमुखतः सर्वेषां च महीक्षिताम् उवाच पाठकः सहितान् समवेतान् कुरुनिति।
चलो